कटुपदार्थः भाति यतोहि ऐदं प्राथम्येन अस्य पदस्य श्रवणं भवद्भिः कृतमेव यतोहि बहुकालात् प्राक् यदा अहं हैदराबाद् नगरे कार्यं कुर्वन् आसम् एकस्यां परियोजनायां तदा एव ममापि अस्य क्षेत्रस्य परिचयः अभवत्। ततः प्राक् तावत् वयं तावत् संस्कृतज्ञाः संस्कृतमात्रमेव पठामः इति तादृशी भावना मनसि वर्तते। संस्कृतस्य यन्त्रसाहाय्येन कथं वा अस्माभिः कार्यं कर्तुं शक्यते इति एतत् सर्वमपि यदा अहं हैदराबाद् विश्वविद्यालये शोधकार्यार्थं प्रविष्टः ततः प्रभृति अहं ज्ञातवान्। आहत्य 10 वर्षाणि अभवन् एतावत् पर्यन्तम् एतस्मिन् क्षेत्रे। अतः यथामति अहम् अत्र वच्मि अस्मिन् विषये। ततः प्राक् आदौ now my presentation focuses on these things. Firstly, I would like to explain the language. What is called language? Bhasha namaka, anantaram bhasha, vyakarana, anantaram sanganakasya, etesham kaha sambandhah vartate iti kinchit vachmi. Tadanantaram natural language processing nama kim tad vishaye kinchit vicharayamah. Tadanantaram asya अनुप्रयोगः कुत्र वा कर्तुं शक्यते, where can we apply this NLP, what are the various applications in natural language processing. We will discuss those things in a detailed manner. Am I audible to everyone? Aham मां श्रोतुं शक्नुवन्ति वा? शक्नुवन्ति शृणोमि। ओके पश्यन्तु तत्र लैंग्वेज भाषा इति यदि उच्यते चेत् भाषा नाम का इति प्रश्ने सति भाष्यते अनेन इति भाषा भाष्यते अनया वा इति भाषा इति किमपि वक्तुं शक्यते। किन्तु भाषा केवलं मानवानां कृते सीमिता वा उत अन्येपि भाषणं कर्तुं शक्नुवन्ति वा इति विजिकित्सा तावत् उदेति। एवं खलु तत्र मया वर्गत्रयं कृतं तत्र humans, animals, machines. Human language is there, animals they have their own language, and machines they do have their concept, they do have the concept called language. यन्त्राणामपि काचित् भाषा वर्तते। वस्तुतस्तु मानवानां भाषा कथं भवति इत्युक्ते ते तावत् ध्वनिम् उत्पादयितुं शक्नुवन्ति। They may produce many different kinds of sounds and they may make interesting sequences of sound patterns. नाम ध्वनयः याः ये वर्तन्ते तैः साकं किञ्चित् सीक्वेन्स् नाम अर्धवतां ध्वनीनां तत्र समुदायः कश्चन भवति, तेनैव अस्माकम् अर्थप्रतिपत्तिरपि भवति इति वयं सर्वेपि जानीमः। एवमेव उच्चरितस्य पदस्य अर्थः कः इति वयं नाम पदेन अर्थस्य कः सम्बन्धः एतत् सर्वं वयं ज्ञातुं शक्नुमः। अनन्तरं भाषया तावत् किं कर्तुं शक्यते इत्युक्ते मनसि ये विचाराः वर्तन्ते, याः भावनाः वर्तन्ते ते वयं सुष्ठुः प्रतिपादयितुं शक्नुमः। विशिष्य एतत् सर्वं किमर्थं वदन् अस्मि इत्युक्ते मानवानां भाषा इत्युक्ते एवं भवितुमर्हति, अस्य भाषा इति व्यवहारः एवं। किन्तु जन्तूनां विषये किं भवति इत्युक्ते they also produce many different kinds of sounds. जन्तवः अपि विविधान् ध्वनीन् उत्पादयितुं शक्नुवन्ति। एवमेव तत्र पश्यन्तु अधुना डिस्टर्बेन्स् वर्तते। हेलो कस्यापि माइक्रोफोन ऑन भवति, कृपया तद् म्यूट कुर्वन्तु, नो चेत् कक्षायां डिस्टर्बेन्स् भवितुमर्हति। धन्यवादाः। So when it comes to the animals, especially the dogs bark, नाम शुनकाः भषन्ति, एवमेव cats purr, बिडालाः तेषां ध्वनिं भवन्तः जानन्ति एव।
एवमेव अश्वः, हॉर्सेस में नेई, लाइन्स में रोर. सो एतत् सर्वमपि जन्तूनां तत्र कश्चन ध्वनिविशेषाः भवन्ति, कश्चन ध्वनिविशेषः वर्तते. तेपि परस्परं सम्भाषणं कुर्वन्ति. कथम् इत्युक्ते तत्र एकम् उदाहरणं वदामि. I don't know whether everyone knows this particular concept. There is a concept called animals can communicate each other. How? For example, bees. Now मधुमक्षिकाः यदि वयं पश्यामः तत्र दिशा अनन्तरं गमनं कुत्र पुष्पाणि वर्तन्ते एतत् सर्वं अन्येभ्यः ज्ञापयितुं ते नृत्यं कुर्वन्ति. नाम ताः नृत्यं कुर्वन्ति, इतस्ततः एवं भ्रमन् नृत्यं कुर्वन्ति. तेन नृत्येन किं ज्ञायते इत्युक्ते अहो तत्र पुष्पाणि वर्तन्ते. एवमेव अन्यः कश्चन मर्कटजातिः, अन्या काचित् जातिः वर्तते, मर्कटजातिः आफ्रिकादेशे. तेपि यत्र कुत्रापि नाम अपायः भवति चेत् ते विचित्रं ध्वनिं कृत्वा सूचयन्ति अन्यान् मर्कटान्. अतः जन्तवः अपि कथञ्चित् तत्र सम्भाषणं कर्तुं शक्नुवन्ति, किन्तु तेषां ये ध्वनयः वर्तन्ते ते तावत् सीमिताः भवन्ति मानवानाम् अपेक्षया. अतएव वेरी लिमिटेड नंबर ऑफ साउंड पैटर्न्स कंपेयर्ड टू ह्यूमन्स. तर्हि भाषा मानवानामपि वर्तते, जन्तूनामपि वर्तते, किन्तु वयं तावत् अस्माकं पार्श्वे बहवः शब्दाः वर्तन्ते ध्वन्यात्मकाः, तेन नाम अर्थप्रतिपत्तिः सम्यक् भवति, किन्तु जन्तूनां विषये तावत् अर्थप्रतिपत्तिः सीमिता भवति. नाम यतोहि तेषां पार्श्वे तावन्तः ध्वनयः न सन्ति इति. अनन्तरं मेशिन् विषये तावत् पश्यामश्चेत् नाम यन्त्राणां तत्र सामर्थ्यं किमस्ति इत्युक्ते दे कैन स्टोर ए लॉट ऑफ डेटा. यन्त्रे तावत् अस्माभिः योजयितुं शक्यते, तत्र स्टोर कर्तुं शक्यते. अनन्तरं दे कैन प्रोसेस द स्ट्रक्चर्स. नाम तत्र यत्किमपि दीयते चेत् तस्य विषये किञ्चित् प्रक्रिया, काचित् प्रक्रिया अन्तः प्रचलन्ती भवति. अनन्तरं मेशिन्स् तावत् परस्परं सम्भाषणं कुर्वन्ति. कथमित्युक्ते यथा वयं सम्भाषणं कुर्मः तथा इत्युक्ते तथा न. तत्र सिम्बल्स् भवन्ति. एकं यन्त्रम् अन्येन यन्त्रेण साकं तत्र तदन्तर्गतः कश्चन सम्बन्धः वर्तते, नाम वैद्युतिकः सम्बन्धः. तेन सम्बन्धेन परस्परं सम्भाषणं कर्तुं शक्नुवन्ति. अनन्तरं मेशिन् लैंग्वेजेस् भवन्ति. नाम वयं भवन्तः सर्वेपि श्रुतवन्तः स्युः, सी लैंग्वेज, पैथान, पर्ल, एतत् सर्वमपि. एताः भाषाः याः वर्तन्ते ताभिः भाषाभिः अस्माभिः तत् सर्वं ज्ञातुं न शक्यते. यन्त्रेण वयं सम्यक् सम्भाषणं कर्तुं शक्नुमः. अहं तावत् यन्त्रभाषां ज्ञातवान्, अनन्तरं साक्षात् यन्त्रेण तावत् सम्भाषणं कर्तुं शक्यते वा मया इत्युक्ते तथा कर्तुं न शक्यते. यतोहि तत्र लिमिटेशन्स् वर्तन्ते. यन्त्रं तावत् 01 नाम तदेव अवगन्तुं शक्नोति. तस्य मेशिन् लैंग्वेज इति व्यवहारः. ततः प्राक् एकं कवरिंग् भवति. एतत् प्रोग्रामिंग लैंग्वेजेस् वा यत्किमपि वा भवतु, तत् दे विल एक्ट एज एन मीडिएटर बिटवीन ह्यूमन्स एंड द मेशिन्स. मध्ये तावत् कश्चन जवनिका इव भवति. प्रोग्रामिंग लैंग्वेजेस् भवन्ति, तत् अस्माभिः अत्र लिख्यते, तत् पुनः तत्र कन्वर्ट् भवति 01 मध्ये. अतः यन्त्रं तावत् तद् अधिगच्छति. तद्वदेव पुनः तत् यत्किमपि ददाति चेत्, यतोहि वयं तावत् मेशिन् लैंग्वेज अपि जानीमः इति कृत्वा तेन वयं ज्ञातुं प्रभवामः, ओहो यन्त्रेण अत्र दोषः आचरितः इति एवं रूपेण. अतः भाषा इति सर्वत्रापि वर्तते, किन्तु तत्र विविधाः भेदाः वर्तन्ते इति ज्ञातव्यम् आदौ. तदनन्तरं पश्यन्तु, आदौ मया किमुक्तं, ह्यूमन् लैंग्वेज, अनन्तरं मेशिन् लैंग्वेज, अनन्तरं एनिमल् लैंग्वेज. अधुना अस्माकं विषयः कः वर्तते, नेचुरल् लैंग्वेज प्रोसेसिंग इति. तत्र नेचुरल लैंग्वेज नाम का, संभव व्यभिचाराभ्यां स्यात् विशेषणम् अर्थवत् इति. तत्र आर्टिफिशियल लैंग्वेज अस्ति इति कृत्वा तन् मा भूति चेत् तदर्थं तत्र नेचुरल लैंग्वेज इति पदं तत्र उपन्यस्तं खलु. तर्हि नेचुरल लैंग्वेज इत्यस्य कः अर्थः इति चेत् तत्र
एवं वक्तुं शक्यते कम्युनिकेटिंग विथ साउंड्स और साउंड पैटर्न्स इज द नेचुरल फॉर्म ऑफ लैंग्वेज नाम ये ध्वनयः वर्तन्ते तैः अस्माभिः तैः ध्वनिभिः अस्माभिः यत्किमपि उच्यते चेत् तत् अर्थवत् शब्दस्वरूपं यदि भवति चेत् तेन अन्यस्य पुरुषस्य अर्थावगतिः यदि भवति चेत् तस्य नेचुरल लैंग्वेज इति अस्माभिः व्यवह्रियते अतः नेचुरल लैंग्वेज इत्यस्य अर्थः अयं वर्तते अनन्तरम् अत्र पश्यामः लैंग्वेज अनन्तरं कंप्यूटर्स एंड ग्रामर लैंग्वेज ग्रामर एंड कंप्यूटर्स एतेषां कश्चन सम्बन्धः वर्तते उत न इति विचिकित्सा भवति तत्र लैंग्वेज इति यदुच्यते तत्र लैंग्वेज मध्ये कोड एन्कोडिंग अनन्तरं डीकोडिंग इत्यपि भवितुमर्हति एन्कोडिंग नाम तत्र भाषणं यद् भवति तस्य एन्कोडिंग इति व्यवहारः एवं when it comes to the speaking that is called encoding when the listener listens to that particular sentences those were uttered by the hearer that means he is decoding the sentences that was uttered by the hearer nama vaktra yaduktam tasya avagamanartham तदन्तर्गत कश्चन प्रकृतिप्रत्ययविभागो वा अर्थो वा यत्किमपि अस्माभिः करणीयश्चेत् नाम श्रोत्रा तस्य डीकोडिंग इति व्यवहारः नाम भाषणं तावत् एन्कोडिंग भवति श्रवणं तावत् डीकोडिंग भवति इति व्यवहारः एवं कथं तस्य सम्बन्धः भवति इति तद् अग्रे द्रक्ष्यामः अनन्तरं तर्हि लैंग्वेज भाषायां तावत् स्ट्रक्चर भवति सिंटैक्स भवति सिंटैक्स नाम वाक्य निर्माणं भवति अनन्तरं पदपदार्थयोः कश्चन सम्बन्धः भवति एवं तर्हि प्रक्रिया तावत् नाम वाक्य निर्माणम् अनन्तरं पदानि भवन्ति अनन्तरम् अक्षराणि भवन्ति वर्णमाला भवति एतत् सर्वमपि या कापि वा भाषा भवत्येव तर्हि भाषाः भिन्नाः इति कथं वक्तुं शक्नुमः वयम् इत्युक्ते तेषां व्याकरणानुसारं कदाचित् प्रक्रियायाः नाम कदाचित् भाषाणां तावत् भेदः भवितुम् अर्हति अतः तन् मनसि निधाय अस्माभिः एवम् उच्यते भाषाः भिन्नाः भवन्ति व्याकरणदृष्ट्या इति अतः मया उक्तं लैंग्वेजेस विल डिफर बेस्ड ऑन देयर ग्रामर्स थ्रू लैंग्वेज वी कैन एक्सप्रेस द फीलिंग्स एंड द अदर्स विल अंडरस्टैंड द मीनिंग तदेव आदौ वक्ता तावत् यत्किमपि वक्तव्यं नाम यत्किमपि अपेक्षते चेत् तत् पृष्टव्यम् इत्युक्ते सः आदौ एन्कोड् करोति नाम पदानां संचयं करोति तदनन्तरं तेषाम् अर्थवतां पदानां तावत् उच्चारणं सः करोति पुनः श्रोत्र एतत् सर्वं श्रूयते अनन्तरं सः एकैकस्य शब्दस्य को वा नाम एकैकस्य पदस्य को वा अर्थः इति सः डीकोड् करोति एतत् भाषाणाम् अनन्तरं भाषायाः विषये अनन्तरं व्याकरणस्य विषये विविच्य वक्तव्यं चेत् तत्र व्याकरणं यद् वर्तते तत् इट विल मैप द सिंटैक्स एंड द मीनिंग नाम पदपदार्थयोः सम्बन्धः वाक्यार्थयोः मध्ये कः सम्बन्धः अस्ति इति तद् व्याकरणमाध्यमेन अस्माभिः ज्ञातुं शक्यते अतः मया लिखितं पश्यन्तु द सिस्टमेटिक रिलेशन बिटवीन सिंटैक्स एंड मीनिंग इज कॉल्ड ग्रामर कश्चन निर्दिष्टः सम्बन्धः वर्तते कयोः इत्युक्ते वाक्यार्थयोः अतः तस्य व्याकरणमिति व्यवहारः वस्तुतः ग्रामर इत्युक्ते तद् एप्ट् पदं नास्ति व्याकरणशब्दस्य अतः ग्रामर इत्युक्ते अधुना व्याकरणमित्येव अस्माभिः स्वीक्रियते फॉर द टाइम बीइंग बट दैट इज नॉट द एप्ट ट्रांसलेशन फॉर द शब्द व्याकरण एंड कंप्यूटर्स कैन स्टोर एंड प्रोसेस लैंग्वेज पश्यन्तु कंप्यूटर्स इतः प्राक् मया उक्तं यत्किमपि अस्माभिः स्टोर कर्तव्यं चेत् यन्त्रे स्टोर कर्तुं शक्यते यदा अपेक्षितं चेत् तत् रिकाल् भवति तेन अस्माभिः यत्किमपि कार्यं कर्तव्यं तद् उपयुज्य तत् सर्वं कर्तुं शक्नुमः किन्तु एतत् सर्वं सिंबॉलिक भवति प्यूर्ली सिंबॉलिक इत्युक्ते 0 1 मध्ये तत् सर्वं कर्तुं शक्यते अस्माभिः अतः तत् सर्वमपि सिंबॉलिक इति उच्यते तत्र
या कापि भाषा नास्ति, हायर लेवल प्रोग्रामिंग लैंग्वेजेस वर्तन्ते, पुनः ते तेषां कंपैलर्स इति व्यवहारः भवति, नाम यत् भवद्भिः उक्तं पर्ल नाम सी लैंग्वेज मध्ये भवन्तः किमपि लिखितवन्तः प्रोग्राम नाम एतत् क्रियते चेत् इदम् आगच्छति इति, तत् यन्त्रं साक्षात् अवगन्तुं न शक्नोति। मया यतः प्राग् उक्तं खलु काचित् जवनिका भवति इति, तत् किमित्युक्ते मेशिन् लैंग्वेज भवति, तत्र 0-1 एव भवन्ति। अधुना चिन्तयन्तु पवनकुमारः इत्यस्य तत् कथं सङ्केतं ददाति इत्युक्ते 0-1-1-1 वा 0-0 किमपि ददाति, तदेव तस्य अवगमः भवति। अतः प्यूर्लि सिम्बालिक् इति मया लिखितम्। अनन्तरम् अत्र पश्यामः अधुना नेचुरल् लैंग्वेज प्रोसेसिंग विषये। ततः प्राक् अलेन् ट्यूरिङ्ग् इति कश्चन पाश्चात्य विद्वान् वर्तते, सङ्गणकतत्त्वज्ञः वर्तते। सः किमुक्तवान् इत्युक्ते ए कंप्यूटर कुड बी कंसिडर्ड इंटेलिजेंट इफ इट कुड कैरी ऑन ए कन्वर्सेशन विथ ए ह्यूमन बीइंग विदाउट द ह्यूमन रियलाइजिंग दे वर टॉकिंग टू ए मशीन। अवगतवन्तः स्युः। अत्र किमुच्यते इत्युक्ते वस्तुतस्तु वयं जानीमः, अहं किमपि वदन् अस्मि इत्युक्ते भवन्तः मया यद् उच्यमानं वर्तते तस्मिन् विषये भवतां तत्र चिन्तनं प्रवर्तते, नाम डीकोडिंग तत्सर्वं प्रवर्तते। अनन्तरं कदाचित् भवन्तः पृच्छेयुः यत्र कुत्रापि संशयाः सन्ति चेत्। किन्तु यन्त्रस्य विषये तथा भवति वा? भवन्तः यन्त्रेण साकं साक्षात् यदा मित्रवत् सम्भाषणं कर्तुं शक्नुवन्ति वा इत्युक्ते तत्र कश्चन क्लेशः वर्तते। यतोहि यन्त्रस्य तावत् मनस् नास्ति, नाम मनः नास्ति, एवं लॉजिक अस्ति किन्तु मनः नास्ति। अतः तदेव उक्तम्, ए कंप्यूटर कुड बी कंसिडर्ड इंटेलिजेंट if it could carry a conversation with a human being without the human realizing that they were talking to a machine। परस्परं यदि अहं यन्त्रेण साकं सम्भाषणं करोमि तदा तावत् यन्त्रं तावत् मित्रवदेव सम्भाषणं करोति, नाम सम्यक् विचिन्त्य तत् सर्वं करोति चेत् मम अहं यन्त्रेण साकं भाषणं करोमि इति मम बुद्धौ तादृशी भावना नोदेति। तदा भवेत् इति अस्य महोदयस्य आशयः। एतत् बहुकालात् प्राक् नाम 19th सेञ्चुरी मध्ये तैः लिखितम्। अधुना आगच्छामः नेचुरल लैंग्वेज प्रोसेसिंग इति विषये। तत् किमस्ति इत्युक्ते इट इज ऑल अबाउट एक्सप्लोरिंग एप्रोप्रिएट स्ट्रक्चर्स इन लैंग्वेज, storing and processing natural languages on computers using standard grammars. Then we can meaningfully process human languages automatically for various purposes। अत्र अस्माभिः अन्वेषणं क्रियते, नाम भाषायां सिंटैक्स भवति, नाम वाक्यनिर्माणक्रमः कश्चन भवति, अनन्तरं तत् कथम् अस्माभिः यन्त्रमाध्यमेन वक्तुं शक्नुमः, अनन्तरं कथं वा एतस्य प्रोसेसिंग तत्सर्वं कर्तुं शक्यते, एतस्याः भाषायाः या कापि वा भाषा भवतु तस्य कथम् अस्माभिः यन्त्रमाध्यमेन प्रोसेस कर्तुं शक्यते, अनन्तरं तदपि कथम् इत्युक्ते मम इच्छा यदा भवति तद्वन्न, तदर्थं किञ्चित् व्याकरणज्ञानम् अपेक्षितं, तद्भाषागतं व्याकरणम् अवश्यं भवेत्। व्याकरणानुसारेण अस्माभिः तत्र वाक्यनिर्माणक्रमः कश्चन वर्तते, अस्तु अयं क्रमः वर्तते, संस्कृतभाषायाः अयं कश्चन क्रमः वर्तते, तद् यन्त्रमाध्यमेन अस्माभिः कथं वा कर्तुं शक्यते। एवं नाम यन्त्रमाध्यमेन कथम् इत्युक्ते अधुना किमपि मया अग्रे वदामि, एप्लिकेशन्स् यदा भवति तदा स्पष्टप्रतिपत्तिः भवति। अधुना एवं चिन्तयन्तु, यन्त्रमाध्यमेन एतत् सर्वमपि नाम सहजभाषाः या वर्तन्ते, नेचुरल भाषाः या वर्तन्ते, लैंग्वेजेस्, तासां भाषाणां यन्त्रमाध्यमेन अस्माभिः कथं वा उपयोगः कर्तुं शक्यते इति। अनन्तरं वित् द हेल्प ऑफ नेचुरल लैंग्वेज प्रोसेसिंग द कंप्यूटर्स कैन एनालाइज, अंडरस्टैंड एंड डिराइव मीनिंग फ्रॉम ह्यूमन लैंग्वेजेस इन ए प्रॉपर वे। पश्यन्तु, इतः प्राक् एलेन् ट्यूरिङ्ग् महोदयेन यदुक्तं तस्य साकारः कथं भवति इत्युक्ते सहजभाषाणाम् अधिगमः यन्त्रमाध्यमेन क्रियते चेत् मया यत्किमपि उच्यते चेत् तत् यन्त्रम् अवगच्छति, अनन्तरं झटिति पुनः प्रश्नमपि कर्तुं शक्नोति। सो देयर विल बी सम सॉर्ट ऑफ इंटरेक्शन बिटवीन द machine and the human. If you can understand, I mean the machine can understand the natural languages. Without Vyakarana it is impossible. You have to understand the Vyakarana, you have to
teach the Vyakarana principles to the machine, and the machine will process all those things in a systematic manner, so that we can somehow, maybe in future, communicate with the machine in a proper manner. And sorry, अत्र यदि पश्यन्ति चेत् भवन्तः NLP इति यद् वर्तते तत्र पुनः विभागत्रयं वर्तते। एवं तत्र विभागत्रयं किमस्ति इत्युक्ते नेचुरल लैंग्वेज अंडरस्टैंडिंग इति कश्चन विभागः वर्तते, एवमेव नेचुरल लैंग्वेज जनरेशन इति कश्चन विभागः वर्तते, नेचुरल लैंग्वेज एक्विजिशन इत्यपि कश्चन विभागः वर्तते। ततः प्राक् एतत् सर्वम् अस्माभिः ज्ञातव्यं खलु। NLP इत्युक्ते एवमस्ति, नाम यन्त्रमाध्यमेन अस्माभिः एतत् सर्वमपि कर्तुं शक्यते। यन्त्र यत्किमपि दीयते चेत् यन्त्रं स्वयं तत् सर्वं विचिन्त्य अभीष्टं तत् ददाति। अधुना रामः ग्रामं गच्छति इति वाक्यं दत्तम्। अत्र कर्ता कः, कर्म किम्, एतत् सर्वं यन्त्रेण वयं ज्ञातुं शक्ष्यामः। तत् कथम् इत्युक्ते व्याकरण अन्तरा अस्माभिः कर्तुं न शक्यते। तद् व्याकरणम् आदौ ज्ञातव्यम् इत्युक्ते साक्षात् वाक्यात् अस्माभिः एतत् सर्वं न क्रियते। नाम there are some basic building blocks, those are called in the language. First thing is phoneme, नाम आदौ वर्णमाला ज्ञानं, नाम अक्षराणां ज्ञानं भवेत्। तदनन्तरम् अक्षराणां समूहः किं भवति, पदं भवति, पदविषयकं ज्ञानं भवेत्। तदनन्तरम् अर्थविषयकज्ञानं, नाम वाक्यविषयकं ज्ञानं भवेत्। तदनन्तरं तयोः मध्ये कश्चन सम्बन्धः वर्तते, तद्विषयज्ञानम्। एतत् सर्वमपि यन्त्राय अस्माभिः पाठनीयं। यन्त्रं तावत् किम्, अस्य पदस्य अयम् अर्थः इति ज्ञातुं न प्रभवति। तद् अस्माभिः कथं वा कर्तुं शक्यते इत्युक्ते तत्र साधनानि वर्तन्ते, तानि साधनानि उपयुज्य अस्माभिः एतत् सर्वमपि कर्तुं शक्यते। तत्र विशिष्य नेचुरल लैंग्वेज अंडरस्टैंडिंग इति विषये किं भवति इत्युक्ते अत्र कथम् अर्थावगमः भवति, नाम यत्किमपि पदं दीयते चेत् कथम् अर्थावगमः, यन्त्रेण कथं वा अर्थावगमः अस्माभिः कर्तुं शक्यते यन्त्रमाध्यमेन। यन्त्रं वा कथम् अवगन्तुं शक्नोति। तत्र हरिशब्दः वर्तते, हरिशब्दस्य नानार्थकवयं हरिशब्दः। तर्हि हरिः गच्छति इत्युक्ते तत्र आकांक्षा उदेति, हरिः नाम सूर्यः वा, अनन्तरं शङ्करचक्रधरः विष्णुः वा, एतत् सर्वमपि अस्माभिः तत्र काचित् विचिकित्सा भवति। तत् यन्त्रमाध्यमेन अस्माभिः परिहर्तुं शक्यते। तत्र साधनानि उपयुज्य, कानिचन साधनानि अस्माभिः उपयुज्य एतत् सर्वं कर्तुं शक्यते। तत् नेचुरल लैंग्वेज अंडरस्टैंडिंग मध्ये भवितुमर्हति। अनन्तरं नेचुरल लैंग्वेज जनरेशन इति यद् वर्तते तत्र भवन्तः यत्किमपि लिंग्विस्टिक एक्सप्रेशन, नाम किमपि वाक्यं वा किमपि भवद्भिः दत्तं, तस्य व्युत्पत्तिः, नाम पदं दत्तं, तस्य व्युत्पत्तिः का भवति, एवं अत्र केन सम्बन्धेन इदं पदं कुत्र अन्वेति, एतत् सर्वमपि यन्त्रमाध्यमेन अस्माभिः कर्तुं शक्यते अस्मिन् क्षेत्रे नेचुरल लैंग्वेज जनरेशन मध्ये। नेचुरल लैंग्वेज एक्विजिशन इत्युक्ते भाषाधिगमः कथं भवति इति एतत् सर्वम् अस्माभिः अत्र पाठ्यते यन्त्राय। तत्र साधनानि बहूनि भवन्ति, तानि वयं पश्यामः। तदनन्तरं अत्र पश्यन्तु, द मोस्ट इम्पोर्टेंट पर्पस, अत्र दोषः वर्तते, पर्पस ऑफ NLP इज टू अंडरस्टैंड लैंग्वेज एंड इट्स सिंटैक्स, नाम भाषा अनन्तरं भाषायाः निर्माणक्रमः यः वर्तते तत् आदौ ज्ञातव्यं, तदेव मुख्यम् उद्देश्यं वर्तते NLP इत्यस्य। एंड हाउ इट इज रिलेटेड टू मीनिंग इन ए सिस्टमेटिक वे इन ह्यूमन लैंग्वेजेस, नाम कथं तस्य सम्बन्धः वर्तते, पदपदार्थयोः कः सम्बन्धः अस्ति, कथं भाषासु एवं भवति इति एतत् सर्वम् अस्माभिः ज्ञातव्यं। नाम NLP इत्यस्य मुख्यम् उद्देश्यम् इदमेव भवति। तत्र प्रोसेस, it involves various steps actually. The processing of a language may involve these things: information extraction, text summarization, question answering, information retrieval इति। तत्र मुख्यानि साधनानि भवन्ति। तत्र इन्फॉर्मेशन एक्सट्रैक्शन इत्यस्य कः अर्थः इत्युक्ते, भवन्तः दृष्टवन्तः स्युः, सर्वेपि अत्र जीमेल इत्यस्य उपयोगं कुर्वन्ति इति मन्ये। अत्र
मेल्स् आगच्छन्ति, प्रतिदिनं यत्किमपि मेल् आगच्छति, अधुना विश्वविद्यालयसम्बद्धं यत्किमपि आगच्छति चेत् तत् अस्माभिः कैलेंडर मध्ये सेव् करणीयमस्ति। कैलेंडर मध्ये यदि भवन्तः सेव् क्रियते चेत् तत् कदाचित् ऑटोमेटिकली सेव् करोति गूगल कैलेंडर। तत् कथं करोति इत्युक्ते तत्र मेल मध्ये एतावान् भागः वर्तते, किन्तु तावान् भागः अस्ति इति कृत्वा तत् सर्वं कैलेंडर मध्ये स्थापयितुं न शक्यते। तत्र यद् अपेक्षितांशः वर्तते, अधुना श्वः मीटिंग वर्तते, नाम इंडिपेंडेंस डे मीटिंग किमपि मेल आगतं, तत्र मध्ये बहवः अंशाः तत्र उपन्यस्ताः, किन्तु तत् सर्वं विहाय इंडिपेंडेंस डे इति यः अंशः वर्तते तन्मात्रं तत् स्वीकरोति। नाम अपेक्षितांशं तावत् नाम बहु बृहत् टेस्ट यद् वर्तते तस्मात् अपेक्षितांशं तावत् विचित्य तत् स्थापयति। तस्य इन्फॉर्मेशन एक्सट्रैक्शन इति व्यवहारः। इदं एनएलपी माध्यमेन अस्माभिः कर्तुं शक्यते। इदम् एकं साधनं भवति, तत् कथम् उपयोक्तव्यम् इति तत् प्रोग्राम्स् तत् सर्वं भवन्ति, तत्र साधनानि भवन्ति, एप्लिकेशन्स् भवन्ति। नाम अत्रापि भाषा आदौ भवेत्, अनन्तरं क्रमः, अनन्तरं तत्र कानिचन साधनानि भवन्ति, तानि उपयुज्य वयं तत् इन्फॉर्मेशन एक्स्ट्राक्ट् कुर्मः। मम अयमेव अपेक्षितः अंशः, अन्यत् सर्वं मास्तु। एतत् कथम् इत्युक्ते तत्र प्रोग्राम्स् भवन्ति, प्रोग्राम्स् द्वारा अस्माभिः एतत् सर्वं कर्तुं शक्यते। तदनन्तरं टेक्स्ट् समरैजेशन् पश्यन्तु। अधुना सर्वेषां तत्र मीटिंग्स् भवन्ति। मीटिंग्स् मध्ये तावत् तत्र अन्ततो गत्वा अस्माभिः मिनिट्स् लेखनीयं भवति, अथवा तत्र पेपर् लिख्यते खलु, रिसर्च् पेपर्, शोधपत्रं लिख्यते। शोधपत्रे तावत् आदौ तावत् किं भवति इत्युक्ते एब्स्ट्राक्ट् भवति। एब्स्ट्राक्ट् इति उच्यते खलु। एब्स्ट्राक्ट् नाम भवद्भिः यत् पत्रं लिखितं तस्यैव सारांशः, सारभूतं तत्त्वं यद् भवति तत् तत्र स्थाप्यते एब्स्ट्राक्ट् मध्ये। तत् टेक्स्ट् समरैजेशन् टूल् द्वारा अस्माभिः कर्तुं शक्यते। नाम बहु बृहत् पत्रम् अस्ति, केनचित् पृष्टं भोः अस्य सारांशः कः, अधुना चिन्तयन्तु शताधिकानि पृष्ठानि वर्तन्ते तस्मिन् पुस्तके वा तत् पत्रे वा, तत् सर्वं तावत् पठितुं यः कोऽपि न शक्नोति, नाम समयाभावात्। तर्हि सारांशमात्रं, सारभूतं तत्त्वं यद् वर्तते तत् कथं वा कर्तुं शक्यते इत्युक्ते टेक्स्ट् समरैजेशन् इति एकं टूल् वर्तते, तेन माध्यमेन अस्माभिः एतत् सर्वमपि कर्तुं शक्यते। एवमेव क्वश्चन् आन्सरिङ्ग् इत्यपि किञ्चित् तत्र सिस्टम् वर्तते। नाम यन्त्रमाध्यमेन सम्भाषणं कर्तुं शक्यते। सम्भाषणम् इत्युक्ते तत्र तस्याः पार्श्वे, यन्त्रस्य पार्श्वे बहु टेक्स्ट् भवेत्, तत्सर्वं चित्वा अधुना चिन्तयन्तु एकं हास्पिटल् मध्ये तत्र क्वश्चन् आन्सरिङ्ग् सिस्टम् वर्तते। मम अयं दोषः वर्तते, किं कर्तव्यं? तत् यन्त्रं साक्षात् तस्य उत्तरं ददाति। कदाचित् तत् युक्तं भवितुमर्हति, यतोहि यन्त्रेण तत् सर्वम् आगच्छति इति कृत्वा कदाचित् दोषाः भवितुमर्हन्ति। अनन्तरं इतोपि मुख्यम् एतद् वक्तव्यं चेत् तत्र क्वश्चन् आन्सरिङ्ग् इत्यस्य गूगुल् यद् वर्तते तत्र गूगुल् असिस्टेण्ट् इति वर्तते खलु। हलो गूगुल् इति उच्यते चेत् वदन्तु यत् अपेक्षितं तत् तत्र किं दूरवाण्यां तावत् वयं द्रष्टुं शक्नुमः। तदपि क्वश्चन् आन्सरिङ्ग् सिस्टम् इत्यस्य उदाहरणं भवितुमर्हति, गूगुल् असिस्टेण्ट् एतत् सर्वमपि। अनन्तरम् इन्फर्मेशन् रिट्रीवल्। इन्फर्मेशन् रिट्रीवल् मध्येपि भवन्तः यत् किमपि अपेक्षितं चेत् नाम तत्र अधुना चिन्तयन्तु, रामायणं वर्तते। रामायणे तावत् अस्मिन् नाम 40,000 श्लोकाः वर्तन्ते, तत्सर्वं युगपत् पठितुं न शक्यते। तत्र अपि इति पदं वर्तते। अपि युक्ताः श्लोकाः यावन्तः वर्तन्ते तेषां तत्र सूची अपेक्षिता। तत् अनेन माध्यमेन भवन्तः द्रष्टुं शक्नुवन्ति। एतदनन्तरम् एप्लिकेशन्स् विषये पश्यामः। तत्र these are the main applications of NLP.
First thing is machine translation. पश्यन्तु NLP इत्युक्ते केचन आङ्ग्लभाषया श्रोतुमपि इष्टाः सन्ति तेषां कृते अपि इच्छिताम् इति प्रार्थ्ये. Okay, so there are some applications of NLP. The first thing is machine translation. So when it comes to this machine translation, see, we often face the problems when it comes to the see, if we are so if we assume that we went to a new place called Germany. So I don't know the German language. So if that is the case, whatever I am going to speak, the listener, he is listening to my words, but he is not in a position to decode the words. Assume that I am speaking in English, but the other person who is a German, he doesn't have any knowledge about the German language. Sorry, English language. So if that is the case, there is a language barrier, right? भाषा अवरोधः वर्तते. तत् कथम् अस्माभिः परिहारः कर्तुं शक्यते? अतः there are some machine translation systems. Okay, so machine translation systems, so based on these machine translation systems, what we can do is, so if you give any input in a source language, for the time being, the source language is English in my case, and the target language will be in German. So because there is a machine translation system, whatever I am going to give in my native language, that should, translate into the target language. Either it can be German or French or Tamil, Telugu, Kannada, doesn't matter. So if you have some system like that, then that will be helpful. So you can reduce the language barrier. भाषा अवरोधः अस्माभिः न्यूनीकर्तुं शक्यते. So that is the main concept of machine translation. And the other one is word segmentation. Word segmentation नाम किं भवति इत्युक्ते पदानां तत्र विच्छित्तिः. उदाहरणार्थं if you take the examples from Sanskrit, so especially in the case of Navya expressions, and you may find a very you may find a lot of compound words. Those will run for pages in Panchatantra and all other tests. So how can we split? See, unless and until if you don't have the knowledge of pada, you cannot be in a position to understand the padartha. So which means you have to understand the padacheda. कस्य पदस्य कः अर्थः इति आदौ अस्माभिः द्रष्टव्यं, किन्तु पदच्छेदः आदौ कर्तव्यः खलु. परवरं रूपं मुकुटं मणि मरीचि मञ्जरी चैत्य चरणयुगलः, that is the compound. So how many words are there? It is a one word compound, right? So inside that, how many components are there? नाम समासे तत् घटकानि पदानि यावन्ति वर्तन्ते तेषां समेषां पदानाम् आदौ ज्ञानं न भवति चेत् अस्माभिः समस्तपदस्य ज्ञानमपि अस्माकं न भवति. तर्हि so we have to understand the meaning of the components, and then we can easily understand the meaning of the entire compound. So but we don't know how to split and where to split, right? So unless and until if you don't have the vocabulary, then it is very difficult. It's not a trivial task. It will be a difficult task, complex task for everyone. So for that, with the help of the word segmentation based on the Vyakarana, based on the rules and based on the dictionaries, we can do this word segmentation. Pada vibhagah kartum shakyate. Anantaram discourse analysis. Discourse analysis इत्युक्ते अधुना महावाक्यं भवति, नाम तत्र भवन्तः श्रुतवन्तः स्युः, सोऽहम् आजन्मशुद्धानाम् एतत् सर्वम् आफलोदय कर्मणाम् इति रघुवंशस्य श्लोकः वर्तते. तदनन्तरं रघूनाम् अन्वयं वक्ष्ये इति पर्यन्तं कुलकं भवति. तर्हि एतस्य नाम एतावन्तः श्लोकाः भवन्ति, तेषां मध्ये कश्चन सम्बन्धः भवति खलु. एकस्य श्लोकस्य अन्य श्लोकेन कः सम्बन्धः भवति, तत् सर्वम् अस्माभिः यन्त्रमाध्यमेन कथं वा कर्तुं शक्यते. तत्र यदि if there is any pronoun
any pronoun is there, then how can we relate that pronoun with the previous word? That should be related with the previous noun or the later one, whether it is the anaphora or cataphora. How can we decide these things? So in Shastras, we have various discussions regarding this discourse analysis and all other things. But how to explain these things with the help of machine? So for that, we need this Vyakarna and Nyaya, some knowledge, and based on those things, we can prepare this tool, discourse analysis. And after that, if you give a sentence, it will relate. Okay, this Saha is related to the previous pada, and there is a prasanga between these two shlokas, and there is a sangati, avasara sangati is there, and various sangatis are there, coherences are there. We can relate these things with the help of these tools. And the other one is parser. Parser is basically sentential analysis. So assume that I have given a sentence, Dashadasya putraha Ramaha Ayodhyam Gatva Brahmanaya Dhanam Dadati. So this is a sentence. So I can say that, okay, these are the, this is a sentence, various words are there. So what is the relation between these words in this particular sentence? If someone asks me, then I can say, okay, these are the relations. So Dasharatha is the Karta, and there is a Abheda Sambandha between Dasharatha Putra and Rama, and so on. I can explain. But can we do this automatically with the help of machine? For that, what are the rules? What are the prerequisites? Yantra madhyame etat sarvam kartum shakyate va iti prashne kartum shakyate. Kadham kartum shakyate ityatra अस्माकम् अधुना तत्र तावद्दूरं न गच्छामः, आरम्भकक्षा वर्तते इति कृत्वा तत् कथं कर्तुं शक्यते इत्युक्ते आदौ तत्र गच्छति नाम ददाति इत्यस्य expectancy, you have to find out the expectancy, akanksha, it expects karta. So there is an agreement between dadati and the karta should be in nominative case, prathama vibhakto bhavet, atah Dasharatha putraha Ramaha, and Dasharatha putraha and Ramaha both are in same cases, so there is a visheshna vishesha bhava sambandha. Like that, we have to write rules based on any programming language, and automatically the machine will convert that particular thing, and it will show the pictorial representation. So this particular Dasharatha putra Rama both are related as visheshna vishesha bhava, and Rama is related to dadati as karta. Like that, it will show. So the parser will explain the various analysis of a given vakya, and it will establish the relation between the words with the kriyapada, or sometimes between the words. So that is the main thing about the parser. And after that, optical character recognition. So see, manuscripts are there, right? So, and we are often found. Excuse me, what is expansion OCR? Optical character recognition. Okay. So the main thing is, in this particular optical character recognition, what is happening? So we often face a lot of problems when it comes to these PDFs. So I would like to convert that PDF to text. There may be some jumbling of word letters and all other things, that problem might happen. So when it comes to these manuscripts or any textual things, tests. So if you can, develop a tool that is called optical character recognition in a PDF or any image, it will identify the characters and it will convert those characters in text format so that you can use the text. So why I am explaining this particular thing is, assume that you would like to work on Ramayana. Excuse me. भवन्तः रामायण विषये कार्यं कर्तुं नाम इच्छन्ति, तत्र विशिष्य रामायण तावत् तद्धितान्तप्रयोगाः कति वर्तन्ते इति एतत् सर्वं ज्ञातुकामाः वर्तन्ते. So how to search? So Ramayana is this vast, right? 24,000 shlokas are there. Is it a trivial task to search the entire Ramayana? So it will take too much time. It's waste of our time also. So in that case, so you can, and you have that PDF version, you have that entire thing in PDF version.
if it is there in test, then you can easily write something and you can search what are the Taditanta Prayogas or what are the things you want to explore, you can explore. But it is not in the test format. Unfortunately, it is in the PDF. So, and you would like to utilize that particular thing. So in such cases, this OCR will help you. What the OCR will do is, it will, identify the characters and it will generate all the letters, those are there in PDF, and it will convert into text format. So that once you get the text format, now you can do whatever you want to. So some sort of reduction in time is happening. So that is the main purpose of OCR. And so maybe I will discuss that sentimental analysis later. So because of the time constraint, and spell checkers are also there. So when it comes to these spell checkers, see, if you when it comes to this word, many of us are using that Microsoft Word. If there is any mistake, it will automatically identify, oh, there is a spelling mistake in this particular thing, right? So similarly, we can develop such type of tools in various languages. That will help. Okay, so that is the concept of spell checkers. And text to speech and speech to text engines are also there. Maya Atyamapi bhashanam kriyate, Maya Atyamapi likhite. If I write anything, that will convert into speech. So if I write I am going, then it will say I am going. So that is the concept of text to speech and speech to text, vice versa. And there are some other concepts like morphological generators and analyzers. So here, when it comes to this morphological generators and analyzers, I will explain those things in a detailed manner. So morpheme, this is a linguistic terminology actually. Morpheme is just a padamichabdaha. It is a minimum meaningful unit is called morpheme in linguistics. Ataha tasya padamiti vyavaharah. Morphological generators ityukte adhuna pashyantu Rama is a pratipadika. Rama is a pratipadika. And if I add a suffix called su, pradhama vibhakti, su pratyaya, then based on some transformations, I'll get the final form as Ramaha. And similarly, in pradhama vibhakti dual case vivachana, if I add a suffix called au, then I will get, after some transformations, madhya sandhi karyani tatra anyani sutrani api bhavanti. After that, I will get the final form as Ramo. So this is called generation. So pratipadika and pratyaya, and after some transformations, it will give the final form as Ramaha. So similarly, Rama Shabda and Pradhama Vibhakti suffixes, Rama Shabda, Dvitiya Vibhakti suffixes, then the machine will automatically generate the final forms. Like Rama Shabda Rupani Vadantu. If someone asks what are the various forms of Rama Shabda, Rama Rama, Rama Rama, Rama Raman, and so on, you can generate these things automatically. So if you write some programs, then you can get all the forms. So the machine will produce all those things. Assume that, so since we are living in a technology world, so I don't see, it is very difficult to carry each and every book with us, right? Wherever you go, it is very difficult to carry those things. So if you have such tools in your available online or in your local host, you can see, okay, these are the forms of Rama Shabda. If there is any problem or there is any doubt regarding a particular Shabda or particular Dhatu, you can open those things and you can get the answers. So this is the use of these tools, NLP tools. And analyzers, nama pada nishpadika, morphological generator ityukte pada nishpadika. एवं रूपाणि दर्शयति, तस्य निष्पादिक इति व्यवहारः। एवं कृत् प्रत्ययाः भवन्ति, तद्धित प्रत्ययाः भवन्ति, तेषां योजनेन कथं भवति, एतत् सर्वं यन्त्रेणापि द्रष्टुं शक्नुमः। Generate all those things. In the same case of analyzers also behave like this only. So the inverse, nama vyatireka, nama
तत्र विपरीततया अस्माभिः यदि क्रियते चेत् नाम तस्य आपोजिट् वैपरीत्यं तत्र यदि क्रियते चेत् तस्य एनालिसिस् इति व्यवहारः रामः इति दीयते चेत् सो रामः इत्यस्य विशेषणं वदन्तु व्हाट इज द एनालिसिस ऑफ द वर्ड रामः इफ आई आस्क एनीवन व्हाट विल बी द आंसर राम शब्द प्रथम that there is another possibility so Rama that will Su yes so that Rama is with Supratyaya. yes Rama Su that Su is not necessary actually we can say this is the analysis नाम रामः इत्यस्य विश्लेषणं किम् अस्ति राम इत्यस्य प्रथमा विभक्ति राम इति प्रातिपदिकस्य प्रथमा विभक्तौ एकवचनं रूपं रामः इति भवति इति खलु वक्तुं शक्यते so that is the analysis so we will get this particular thing in our mind immediately if someone asks the analysis of the word ramah apart from that there is another analysis that is also available ra dhatu is there is a dhatu called ra dane ityasmat dhatoh ityasya धातोः लट्लकारे उत्तमपुरुषस्य लट्लकारस्य उत्तमपुरुषस्य बहुवचनं रूपं रामः भवति राति रातः रान्ति रासि रातः रात रामि रावः रामः that is also there so it will show ra dhatu latlakara uttamapurusha bahuvachana so you will get these analysis various analysis of those forms with the help of the analyzers so akasmat यं कमपि पृच्छामश्चेत् एकं वा द्वयं वा दातुं शक्नोति अधुना चिन्तयतु अधिकाधिकं विश्लेषणानि भवन्ति चेत् सः दातुं न शक्नोति किन्तु यन्त्रेण यदि क्रियते चेत् प्रोग्राम किमपि लिख्यते चेत् यन्त्रमाध्यमेन वयं झटिति अधुना चिन्तयन्तु एकस्य पदस्य 7 विश्लेषणानि सन्ति न्यूनातिन्यूनं केचन वक्तुं प्रभवन्ति विरलाः किन्तु सर्वेषां तावत् तद् युक्तं न भवति अतः यन्त्रमाध्यमेन अस्माभिः एतत् सर्वं क्रियते चेत् झटिति अस्मिन् प्रसङ्गे तावत् इदं मया स्वीकर्तव्यम् इति ज्ञानं भवितुम् अर्हति तदेव अस्य अपरम् उद्देश्यमस्ति and the other one is word sense disambiguation आचार्यः मम समयः अस्ति वा इतोपि 5 निमेषाभ्यन्तरे अहं चिन्ता मास्तु आम् सो अन्तिमम् अस्ति वर्ड सेन्स डिसambiguation इति सेन्स नाम अर्थः वर्ड सेन्स नाम पदस्य अर्थः यः वर्तते तद् विषयिणी जिज्ञासा विचिकित्सा एम्बिग्विटी इति उच्यते खलु तत्र अधुना पश्यन्तु अहम् एवं वदामि आङ्ग्लभाषायाम् एकं वदामि अनन्तरं संस्कृतं प्रति आगच्छामि I saw a man with a telescope इति मया लिखितम् एवं तस्य अर्थः कः I saw a man with a telescope so there is a ambiguity right कथम् अस्ति इति वदामि पश्यन्तु I am having a telescope and I saw a man this is one analysis and the other one is I saw a man who is holding a telescope are you able to follow this thing so this is called ambiguity नाम तत्र संशयः वर्तते वस्तुतस्तु भाषाणां स्वभावः अयमेव वर्तते तत्र ambiguity अवश्यं भवत्येव सो पश्यन्तु तत्र स्पष्टप्रतिपत्ति नाम स्पष्टरूपेण यः कोऽपि न वदति तत्र अस्माभिः लक्षणापर्यन्तं तत्सर्वं गन्तव्यं भवति तत्सर्वम् अधुना मास्तु सा विचिकित्सा न दूरीक्रियते तावत् पर्यन्तं क्लेशः भवति पश्यन्तु वयं तावत् कथञ्चित् तत् परिहर्तुं शक्यते if we have some sort of context then we can easily disambiguate that particular thing and one more example I will give I saw a bat saw a bat so here aham bat iti kashchana क्षीरदः वर्तते जन्तुः वर्तते जन्तुविशेषः वर्तते
तं दृष्टवान् इत्यर्थः भवति। अनन्तरम् अहं बैट् नाम लघुडः भवति खलु क्रिकेट् क्रीडायाम् उपयुज्यमानं वर्तते तस्य निर्माणं कृतवान् सा मिल्स् इति उच्यते खलु तत् नाम अर्थद्वयं भवति। दिस् इस् काल्ड् एम्बिग्विटी। एवं तर्हि नाम संशयं विना यावच्चित् अस्माभिः उच्यते वाक्यं तावता स्पष्टप्रतिपत्तिः भवति श्रोतॄणाम्। एवं खलु। तर्हि यन्त्रस्य विषये तावत् किं यन्त्रं तावत् स्वयम् अवगच्छति वा इत्युक्ते यन्त्रस्य तावत् मनः नास्ति इति आदौ उक्तं खलु, अतः यन्त्रस्य विषये क्लेशः भवति। तर्हि कथं वा एतत् सर्वं कर्तुं शक्यते? तदर्थं तावत् तत्र साधनानि निर्मीयमानानि वर्तन्ते। अधुना पश्यन्तु, हरिः शशकं भक्षयति इति संस्कृते वाक्यमस्ति। हरि ईट्स् rabbit. हरि ईट्स् rabbit. तर्हि हरि शब्दस्य कः अर्थः अत्र इति प्रश्नः भवति। What is the meaning of the word hari? Since hari is a synonymous word, it has 14 meanings according to Amarkosha. So how can we disambiguate? Hari nama ashvaha, suryaha, kiranaha, vishnuhu, mandukaha, kapihi, sarpaha, simhaha, gajaha, एतत् सर्वं नाम इतोपि वर्तन्ते। तर्हि येषु कः तत्र युक्तः इति कथं वा अस्माभिः ज्ञातुं शक्यते? वयं तावत् वक्तुं शक्नुमः हरिः शशकं भक्षयति इत्युक्ते we can eliminate all the possibilities based on some logic actually. Hari is eating rabbit means the Hari should be a non-vegetarian. I mean saha मांसाहारी भवति, right? So हरिः नाम विष्णुः न खादति, सः रक्षति। एवं किं मण्डूकः शशकं भोक्तुं न शक्नोति, खादितुं न शक्नोति। तर्हि कपिः तदपि न, कुत्रापि अस्माभिः न दृष्टं। तर्हि सिंहः अनन्तरं सर्पः। तर्हि अनयोः मध्ये कः तत्र युक्तः भवितुम् अर्हति इति प्रश्ने we will use some logic. So you have to understand the meaning of the bhaksha dhatu. So whenever it comes to the bhaksha dhatu, there is an activity that is called galabilada sanyoganukula vyaparaha. You have to chew if you want to eat, right? You have to use this type of activity, chewing, by using your upper jaw as well as lower jaw, right? So that is the meaning of bhaksha dhatu. So that will be applicable to the simha only. So that activity involves lion. I mean, lion has that sort of activity. It can perform that activity. What about sarpa? Sarpa, it will not chew. It will swallow, gilati, nigalati. So based on this information, we can easily eliminate the ambiguity. So what about the machine? So for that, we have to give some extra information. So you have to say bhaksha dhatu. Bhaksha means someone is eating. Okay. So you have to give that should be inanimate. I mean, that should not be a person. That should not be a devata. In the case of Hari, that should not be animal apart from simha. Like that, we have to give various information, and you have to explain the meaning of the dhatu. Then it will easily identify. And similarly, I will give the another example in English. This is my last example. So I am going to the bank. So how you can understand this particular sentence? Whether it can be a financial bank or the bank of the river. So there is an ambiguity. Unless and until if you don't provide the context, it will be very difficult. So it is obvious actually. So he has already said that okay, today someone is creating some 20,000 in my account. So hence I am going to the bank to withdraw that particular amount, something like that. So he said that I am going to the bank, that's it. And previously he said that the context, why he is going to the bank. But there is a gap. How can we understand this particular thing? So if we provide some sort of context, then only we can easily understand the entire meaning of the sentence. In the same manner, we have to provide some sort of extra information to the machine so that it can automatically disambiguate the senses, various senses.
So yes, so yeah, this is the introductory lecture. From next lecture onwards, we will go into details actually. So what is the concept of these things? How can we get insights from the Panini framework and all other things? We can get those details in a detailed manner in the coming classes. Sir, please So go if you through. have any doubts, अस्माकम् एकं पुस्तकमस्ति किल, एसेन्शियल् रील् पुस्तकमस्ति किल, अत्र नेचुरल् yes, लाङ्ग्वेज् yes. प्रोसेसिङ्ग्, तद् Yes, yes. पुस्तकमाश्रित्य श्वः आरभ्य वयं, श्वः न परश्वः आरभ्य Yes, वर्गाः sure. भवन्तु इति प्रार्थये। यतोहि Sure. So yes, this is the introductory level, sir, actually, अस्तु so that you can understand the gist of the NLP. I mean, what exactly NLP is. So that's what I have shown this, various examples I have provided, and so that you can get some sort of idea. Now bhavatam कश्चन ओहो एवं भवति NLP विषये इति किञ्चित् कश्चन अवगमः भवतु इति एकवारं मया इदं कृतम्। इतः परं तावत् वयं तत्र मन्दं इंट्रोडक्शन समीचीनम् आसीत्, अपेक्षते एव, तत्र सन्देहः नास्ति। एवं धन्यवादः आचार्याः। तत्र एतत् इतोपि तत्र NLP पुस्तकमिदस्ति, तस्मात् अहं पाठयामि, तदपेक्षया किञ्चित् बहिर्गच्छामि, नाम तत् किञ्चित् प्राक् लिखितमस्ति, अधुना न्यू ट्रेण्ड्स् अपि वर्तन्ते, रैट्? सो कदाचित् तेषामपि तत्र परिचयः अवश्यं मया करिष्यते च। एवम्। सो भवतां यदि एकेपि संशयाः सन्ति चेत् ते प्रष्टुम् अर्हन्ति। नमस्ते आचार्य। कश्चन सन्देहः तत्र तत्र मेशीन् ट्रान्स्लेशन् इति विषये किञ्चित् उक्तं किल? आम्। मम सन्देहः अयं भवति, देयर शुड बी अ मीडिएटर। Yes. Shouldn't it? So do they vary accordingly, or there should be only one mediator between translating two languages, right? If you have, sir, there are two types of approaches. So one is, for example, if you develop a particular machine translation system, for example, Sanskrit Hindi machine translation system is there. So if you develop that particular thing, and if you want to develop another system is Hindi English system. Now, if you want to develop Sanskrit English, then Hindi will be the mediator actually. Okay. So it changes accordingly, right? Yes. Okay, fine. And one more thing, sir. Yes. In the process of word segmentation, yes. इदानीं गर्भेश्वरत्वम् अभिनवयवनत्वम् अप्रतिमरूपत्वम् अमानुष्यत्वम् इत्यत्र पदच्छेदः करिष्यते इत्युक्तम्। तत्र कुत्रचित् उदाहरणार्थं नयोनयः इत्यस्ति, तत्र प्रश्लेषणं कदापि न श्रूयते किल? आचार्यः एकनिमिषं, तत्र स्क्रीन् शेरिङ्ग् कृपया स्टाप् कुर्वन्तु, यतोहि यः अत्र प्रश्नं करोति तत् अन्येन द्रष्टुं शक्नुवन्ति। ओके कृतम् अधुना। अस्तु अधुना द्रष्टुं शक्नुवन्ति वा? चिन्ता नास्ति। आचार्यः वदन्तु, पृच्छन्तु। तत्र प्रश्लेषणादिविषये तत्र श्रोतुं न शक्नुवन्ति किल? प्रश्लेषणादिकं विषये तत्र श्रोतुं न शक्नुवन्ति इत्युक्ते तत्र केवलं स्पष्टप्रतिपत्त्यर्थं तु एव खलु, अतः तस्य आवश्यकता नास्ति खलु वस्तुतः। किन्तु अर्थे तत्र अर्थे भेदः किल? नास्ति तत्र नयोनयः इत्यत्र न योनयः इति एवं भवति, नयः इत्यपि भवति मराठी इति भवताम् अभिप्रायः खलु। तत् उभयोपि यन्त्रेण अस्माभिः द्रष्टुं शक्यते। यन्त्रं तावत् उभयोपि दर्शयति। यन्त्रं तावत् कथं दर्शयति इत्युक्ते तत्र डिक्षनरी मध्ये अपि एकवारं गच्छति, अनन्तरं तत्र various possibilities, it will show various possibilities tatra, which means it will go through the morphological analysis, as you said. Yes. इत्युक्ते एते संकेताः सर्वे मिलित्वा एव प्रवर्तन्ते। एवं धन्यवादः आचार्य। अन्येषां संशयाः सन्ति वा?
सम्यक् उक्तम् आचार्य, भवद्भिः सम्यक् निरूपितम् इत्यतः चिन्ता नास्ति। धन्यवादाः। इतोपि यदि संशयाः सन्ति चेदपि भवन्तः what we can do with the information of NLP? What, sir? What we can do with the information of NLP? With the information of NLP. NLP information. You can see in the next coming class we can explain. I don't. It is a time of time out. That is why you can say answer at the next session. Yeah. See, after the completion of this workshop, you will get the answer. Definitely. I presume that definitely you will get the answer. If not, then definitely I will explain. Okay, thank you. Yeah. So, any other comments or any other queries? Just 1 minute. Okay. क्षम्यताम् पृच्छन्तु। यदि संशयाः इतोपि सन्ति अथवा न सन्ति चेत् भवतु, यदि सन्ति चेत् उदयकुमार महोदय वा मम मेल ID अपि वर्तते तेषां निकटे, ते यच्छन्ति भवन्तः संशयान् तत्र आचार्यः वाट्सप् ग्रूप् निर्मितमस्ति, आचार्यमपि तत्र योजयामि, तद्वारा प्रष्टुं शक्यते, चिन्ता नास्ति। एवं तत्र वाट्सप् ग्रूप् मध्ये तावत् मम कश्चन क्लेशः भवितुम् अर्हति, यतोहि मया तावत् सेटिङ्ग्स् मध्ये कृतम्, अतः भवन्तः तत्र अन्यथा मा चिन्तयन्तु, तत् मया एक्सेप्ट् न क्रियते, मया न अङ्गीक्रियते इति, अहम् अङ्गीकरिष्यामि, तत् लिङ्क् प्रेषणीयं भवति, तत् अस्तु चिन्ता नास्ति। एवम् आचार्य, तर्हि बुधवासरे पुनः 7:00 8:00 अस्तु इदानीम् अद्यतनकक्षा अत्र समाप्यते। धन्यवादाः आचार्यः, धन्यवादाः सर्वेभ्यः अपि धन्यवादान् अहं प्रकाशयामि। श्रूयते किल? श्रूयते किल? ഡീറ്റെയിൽസ് കിട്ടിയില്ല. श्रूयते किल? डीटेल्स् अत्र ये भागं कृतवन्तः सर्वेभ्यः अपि अहं धन्यवादान् प्रकाशयामि। श्वः वर्गः नास्ति, परश्वः बुधवासरे 7:00 8:00 वर्गः भविष्यति। यथा अद्य सर्वे समये आगतवन्तः, तद्वत् बुधवासरे अपि सर्वे समये एव आगच्छन्तु इति प्रार्थये। बुधवासरे वर्ग अनन्तरं 15-10 निमेषान् स्वीकृत्य अस्माकं परिचयं वयं कुर्मः। अत्र केरळराज्यात् बहिः अध्यापकाः अत्र आगतवन्तः सन्ति, अतः सर्वेषाम् अस्माकं परिचयः अवश्यं करणीयः वर्तते। अतः तदर्थं परश्वः समयः अस्माभिः कल्प्यते। सर्वेभ्यः अपि एकवारमपि धन्यवादान् प्रकाशयामि। नमो नमः। संगमेशित् सार എന്തെങ്കിലും ചോദിച്ചോ? ഇന്ന് മുതൽ തുടങ്ങണമെന്നേ പറഞ്ഞോളൂ. എന്റെ ഡീറ്റെയിൽസ് ഏതൊക്കെ ദിവസങ്ങളാണ് ക്ലാസ് ഉള്ളത്, എന്നാ കഴിയണം? സാറ് 1-2 തവണ ഞാൻ വിളിച്ചിരുന്നു, സാറ് കോൾ എടുത്തില്ല എന്നുള്ളതാണ് സത്യം. പിന്നെ എനിക്കറിയാം മാഷ് തിരക്കിലായിരുന്നു, എനിക്കറിയാം, അതുകൊണ്ട് തന്നെ അപ്പൊ കുഴപ്പമില്ല. തിങ്കൾ ബുധൻ വെള്ളി ദിവസങ്ങളിലാണ് വർക്ക്ഷോപ്പ്. വൈകിട്ട് 7 മണി മുതൽ 8 മണി വരെയാണ് വർക്ക്ഷോപ്പ് ഉണ്ടാവുക. അതിൽ 3/4 മണിക്കൂർ സാറിന് ലെക്ചർ ചെയ്യാൻ അവസരം കൊടുക്കണം, ബാക്കി 15 മിനിറ്റ് ഡിസ്കഷൻ വെക്കാന്നാണ് സാറ് പറഞ്ഞിട്ടുള്ളത്. പക്ഷേ ഇന്ന് സാർ 8:05 വരെ സാറിന്റെ ക്ലാസ് എടുത്തു. അത് കുഴപ്പമില്ല, നമുക്കത് എന്താ പറയുക, ഒരു 8 മണി എന്നുള്ളത് 8:15 ആവും ചിലപ്പോൾ. ബുധനാഴ്ച മാത്രം നമുക്ക് ലേശം നേരം കൂടി എക്സ്റ്റെൻഡ് ചെയ്യേണ്ടി വരും. കാരണം നമ്മൾ എന്തായാലും ഒരു 10-50 പേരുള്ളൊരു ഗ്രൂപ്പാണിത്. കേരളത്തിൽ നമ്മൾ പരിചയക്കാരുണ്ട്, പരിചയക്കാരല്ലാത്തവരും ഉണ്ട്. അപ്പോൾ നമുക്കൊന്ന് പരിചയപ്പെടാൻ ഒരു ഐസ് ബ്രേക്കിംഗ് ഒരു സെഷൻ. മണിക്കൂറോ അരമണിക്കൂറോ നീണ്ടു പോകേണ്ട കുഴപ്പമൊന്നുമില്ല, നമ്മളെല്ലാരും ഇപ്പൊ ഫ്രീ അല്ലേ? അതെ, അത് ശരി, കുഴപ്പമില്ല. അല്ല, ഞാൻ പറഞ്ഞതാണ് ഒരു സമയം നമ്മൾ അതിന് വെക്കണമല്ലോ, ലേശം അങ്ങോട്ട് നീണ്ടാലും നമ്മൾ സമയം വെക്കണം, അതുകൊണ്ട് പറഞ്ഞു. അപ്പൊ ഓക്കെ, എല്ലാവർക്കും
തയ്യാറല്ലേ എല്ലാവർക്കും? കുഴപ്പമില്ലല്ലോ. മറ്റന്നാൾ നമുക്കൊരു 8 മണിക്ക് ശേഷം ക്ലാസ് കഴിഞ്ഞതിന് ശേഷം ഒരു എന്താ പറയാ പരിചയപ്പെടാൻ ഒരു സെഷൻ വെക്കാം. ഓക്കെ ഓക്കെ ഓക്കെ, എന്നാ ശരി, നമുക്കിന്ന് സൈൻ ഔട്ട് ചെയ്യാം. ബൈ, ഗുഡ് നൈറ്റ് ഓൾ. ബൈ ബൈ.